श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः। लङ्कायां तु कृतं कर्म घोरं दृष्ट्वा भयावहं राक्षसेन्द्रो हनुमता शक्रेणेव महात्मना अब्रवीद्राक्षसान् सर्वान् ह्रिया किञ्चिदवाङ्मुखः धर्षिता च प्रविष्टा च लङ्का दुष्प्रसहा पुरी। तेन वानरमात्रेण दृष्टा सीता च जानकी प्रासादो धर्षितश्चैत्यः प्रवरा राक्षसा हताः आविलाच पुरी लङ्का सर्वा हनुमता कृता। किं करिष्यामि भद्रं वः किं वा युक्तमनन्तरम् उच्यतां नः समर्थं यत् कृतं च सुकृतं भवेत्। मन्त्रमूलं हि विजयं प्राहुरार्या मनस्विनः तस्माद्वै रोचये मन्त्रं रामं प्रति महाबलाः। त्रिविधाः पुरुषा लोके उत्तमाधममध्यमाः तेषां तु समवेतानां गुणदोषौ वदाम्यहम्। मन्त्रिभिर्हितसंयुक्तैः समर्थैः मन्त्रनिर्णये मित्रैर्वापि समानार्थैः बान्धवैरपि वाहितैः सहितो मन्त्रयित्वा यः कर्मारम्भान् प्रवर्तयेत् दैवे च कुरुते यत्नं तमाहुः पुरुषोत्तमम्। एकोऽर्थं विमृशेदेकः धर्मे प्रकुरुते मनः एकः कार्याणि कुरुते तमाहुः मध्यमं नरम्। गुणदोषावनिश्चित्य त्यक्त्वा धर्मव्यपाश्रयं करिष्यामीति यः कार्यम् उपेक्षेत् स नराधमः। यथेमे पुरुषा नित्यम् उत्तमाधममध्यमाः एवं मन्त्रा हि विज्ञेयाः उत्तमाधममध्यमाः। ऐकमत्यमुपागम्य शास्त्रदृष्टेन चक्षुषा मन्त्रिणो यत्र निरताः तमाहुः मन्त्रमुत्तमम्। बह्व्योऽपि मतयो भूत्वा मन्त्रिणाम् अर्थनिर्णये पुनर्यत्रैकतां प्राप्ताः स मन्त्रो मध्यमः स्मृतः। अन्योन्यम् अतिमास्थाय यत्र सम्प्रतिभाष्यते न चैकमत्ये श्रेयोऽस्ति मन्त्रः सोऽधम उच्यते। तस्मात् सुमन्त्रितं साधु भवन्तो मतिमत्तमाः कार्यं सम्प्रतिपद्यन्ताम् एतत्कृत्यं मतं मम। वानराणां हि वीराणां
सहस्रैः परिवारितः रामोऽभ्येति पुरीं लङ्काम् अस्माकम् उपरोधकः तरिष्यति च सुव्यक्तम् राघवः सागरं सुखं तरसा युक्तरूपेण सानुजः सबलानुगः समुद्रमुच्छोषयति वीर्येणान्यत्करोति वा अस्मिन्नेवं गते कार्ये विरुद्धे वानरैः सह हितं पुरे च सैन्ये च सर्वं सम्मन्त्र्यतां मम इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः।